इदानीम् अस्माकं कारकप्रकरणस्य लघुशब्देन्दुशेखरस्य कारकप्रकरणस्य प्रथमं सूत्रं प्रातिपदिकात् लिङ्गपरिमाणवचनमात्रे प्रथमा। अत्र विचारः प्रचलन् वर्तते पूर्वतः। तत्र प्राचीनमतस्य कौमुदी ग्रन्थस्य निरूपणं कृतं। तदनन्तरं परेषु इति ग्रन्थद्वारा प्रवृत्तिनिमित्तदाश्रयः इत्यादिरूपेण आचार्येण नागेशमहोदयेन स्वपक्षः निरूपितः। तथा च तत्र प्रातिपदिकस्य अर्थः लिङ्गमपि वर्तते इत्यत्र अनेकानि उदाहरणानि प्रमाणत्वेन सूत्राणि उपस्थापितानि। समोर्नपुंसकात् प्रथमाच्छतो नपुंसी स्त्रियाम् इति सूत्रस्य भाष्यरीत्या इत्यादिकं सर्वम् उक्तम्। गतव्याख्याने अस्माभिः अस्मिन् विषये यथामति यथाशास्त्रं प्रतिपादितम्। इदानीम् इयं पंक्तिः समायाति अभिहिते प्रथमा इति वार्तिकस्य तत्तद् प्रातिपदिकार्थगत कारकशक्तौ अन्येन अभिहितायां स्वार्थे प्रातिपदिकात् प्रथमा इत्यर्थ इति न तद्विरोधः। एतेन तन्नये कारकस्य प्रत्यार्थत्वं तव तु तन्नेति विरोधः इत्य अपास्तम्। अत्र पंक्ति वर्तते एतेन तन्नये। अत्र तत्पदेन वार्तिककारस्य ग्रहणं तस्य नयः तन्नयः तदसिद्धान्ते। अर्थात वार्तिक मते कारकस्य प्रत्यार्थत्वं तव तु प्रातिपदिकार्थमात्रे वर्तमानात् प्रातिपदिकात् प्रथमा प्रातिपदिकार्थे इति या कथनवादी वर्तते तस्य मते तु न प्रत्याकारकः कारकस्य प्रथमार्थत्वं भवेत् तन्नेति इति कृत्वा सूत्र विवरणस्य वार्तकेन साकम् अस्माकं केनचिद् विरोधाय उद्भावितः आसीत्। एतेन अपास्तम्। अयं नास्ति अत्र विरोधः। कुतः? सूत्रार्थ प्रातिपदिकात् लिंग परिमाण वचन मात्रे प्रथमा अस्य सूत्रस्य तथा च अभिहिते प्रथमा इति वार्तिक वचनस्य अस्माकं कश्चन विरोधः नास्ति। किन्नास्ति? कश्चन विरोधः नास्ति इति कृत्वा अस्माकम् आचार्यः अत्र वदति। तथा च अत्र अस्माकं कथन नास्ति तदेव इदानीं वयं नागेश पंक्त्या उपपादयामः।
अभिहिते प्रथमा इति वार्तिकस्य तत्तत अस्य वार्तिकस्य कः अर्थः? सामान्यतया अव्यधायी इति अभिहितं तस्मिन् अभिहिते अभि उपसर्गपूर्वकात् वृद्धाय धारण पोषणयो इति धातुतः अयम् अभिहित शब्दः निष्पन्ना तधातेरिहि इत्यादि सूत्र सहायेन तथा च तस्य अर्थः भवति अभिहित शब्दस्य अर्थः कथनम् उक्तम्। एवञ्च अभिहिते प्रथमा तदानीम् अभिहितन्नाम उक्तम् केन उक्तम् इत्याकाङ्क्षायां तत् अस्माकम् अनेके पक्षाः समायान्ति। तो सामान्यतया भाष्यकारेण अभिधानञ्च प्रायः तिङ्कृतद्धित समासैः इति अग्रे आयाति अयं पाठः। इदानीम् अस्माकं वार्तिककारेण उक्तम् अभिहिते केन अभिधानं तर्हि सामान्यतया तिङः अभिहिते तर्हि तिङ् प्रत्ययः अस्माकं लह कर्मणि च भावे च कर्मकेभ्यः इति सूत्रसहायेन कुत्र भवति तिङर्थः कर्ता कर्म एवम् आगच्छति। तदानीं कर्ता कर्म तु अस्माकं कारकम् तर्हि अभिहिते कर्तरि अभिहिते कर्मणि प्रथमः स्यात्। एतावता प्रथमा विभक्तेरपि अर्थः यस्मिन्नर्थे प्रत्ययः स तस्य अर्थः इति कृत्वा प्रथमायाः अपि अर्थः किं स्यात् कर्ता कर्मादिकं भवेत्। एतावता कर्ता कर्मादिकं तत्तात्पर्यं कारकत्वं प्रत्यार्थः भवेत् इति कृत्वा वार्तिकवचनात् समायाति अस्माकं प्रथमायाः अर्थः कारकत्वम्। सूत्ररीत्या समायाति प्रथमायाः अर्थः प्रातिपदिकार्थः। अतः अयम् अस्ति कश्चन विरोधः। कुतः वार्तिककारः वदति तस्य वार्तिकवचनं वदति किमस्ति अस्माकं सा अभिहिते कथितम् अभिहित विवरणद्वारा भाति तस्य प्रथमायाः कारकत्वम् अस्य मते प्रथमायाः प्रातिपदिकार्थत्वम् इति कृत्वा कश्चन भेदः समागतः। कश्चन तत्र विरोधः भाति उभयोर्मध्ये। तं विरोधम् अपि नुदति आचार्यनागेशः। तत्र कथयति किमस्ति अस्माकम् अभिहिते प्रथमा इति वार्तिकस्य खलु अयं खलु अर्थः वर्तते। यः श्रुतार्थः अभिहिते प्रथमा तदानीं कुत प्रथमः स कथयति स्वार्थे प्रथमा। अभिहित शब्दः स्वार्थनां प्रातिपदिकार्थे प्रथमा इति कथं वदति। तदानीं वार्तिकस्य इदानीं विवरणं करोति। यतोहि अभिहिते प्रथमा वार्तिक यः अर्थः तस्य सूत्रस्य तदेव विवरणम् इति कृत्वा अत्र विवरणं करोति। अभिहिते प्रथमा इति वार्तिकस्य तत्तत् प्रातिपदिकार्थगत। यतोहि अस्माकं कारकत्वमपि प्रातिपदिकार्थ एव। तत्र तत्तद प्रातिपदिकार्थगतया कारक शक्ति वर्तते। यतोहि शक्ति ही कारकं शक्ति मत कारकं इति द्वौ पक्षौ भवतः। शक्ति ही कारकं नाम शक्तिपदेन अत्र कारकत्व
व्याप्यो धर्मः कारकत्वञ्च ग्राह्यम् तथा च शक्तिपदेन अत्र सामर्थ्यम् सामर्थ्यन्नाम अत्र धर्मः वृत्तिमत्वं धर्मत्वम् इति कृत्वा सामर्थ्यं कुत्रापि तिष्ठति इति कृत्वा शक्तिः नाम धर्मः शक्तिमान् नाम धर्मी तर्हि शक्तिः कारकम् एतस्य तात्पर्यं कर्तरि यः वर्तते शक्तिः कर्तृत्वं तदेव अस्माकं कारकम् इति एकः कल्पः। अपरः कल्पः तत्र कर्तरि एतावता कर्ता एव अस्माकं कारकम् तदानीं कर्तृत्व शक्तिमान् अयं वर्तते इति कृत्वा शक्ति मत कारकम् अयं पक्षः आयाति। तथा च अत्र शक्तिः कारकम् इति पक्षम् अंगीकृत्य आचार्य नागेशः अत्र अभिहिते प्रथमा इति वार्तिकस्य विवरणं करोति। तत्तत् प्रातिपदिकार्थगत कारक शक्तौ अन्येन अभिहितायाम् अन्येन केन तिङादिना अभिहितायाम् उक्तायाम् कस्याः उक्तायाः कारक शक्तौ तद्वृत्ति या धर्मः कारक शक्तीनां कारकत्वं कारकत्व व्याप्य कर्तृत्व कर्मत्व करणत्व संप्रदानत्वादिकं यथा यथं द्रष्टव्यं भवद्भिः। एतावता तत्रागच्छति अस्माकं कारकशक्तौ अन्येन अभिहितायां यदा कारकशक्ति तिङादिना अभिहिता भवति तदानीं कः भवति सः कथयति स्वार्थः भविष्यति नाम प्रातिपदिकार्थः। तस्मिन् प्रातिपदिकार्थे वर्तमानात् प्रातिपदिकात् प्रथमा सूत्रकार मतेपि स्वार्थे वर्तमानात् प्रातिपदिकात् प्रथमा वार्तिककार मतेपि स्वार्थे वर्तमानात् प्रातिपदिकात् प्रथमा। एतावता द्वयोः विरोधः नास्ति द्वयोः ऐकमत्यं वर्तते ऐक्यं वर्तते उभयोः मध्ये परस्पर नास्ति कश्चन विरोधः इति आचार्येण अत्र प्रतिपादितम्। इदानीम् अस्माकं यदा कारकशक्तौ अन्येन विहितायां शक्ति उक्ता वर्तते तदानीं वर्तते यस्मिन्नर्थे प्रत्ययः तो अर्थः उक्तः उक्तोऽर्थो अन्तर्भूतः प्रातिपदिकार्थः सम्पन्नः प्रातिपदिकार्थमात्रे प्रथमा इति अर्थः परिवर्तितो भवति। तर्हि कर्मणि अर्थे प्रत्ययः तर्हि कर्मार्थः उक्तः कर्मत्व अर्थः कर्मत्वम् अर्थः या वर्तते स उक्तः उक्तः या अर्थः सः अन्तर्भूता भवति सः निगूहितं भवति। यथा गंगायां तत्र नालिकाजलं पतितं भवति तदानीं गंगायां सः किं भवति निहितं भवति अन्तर्भूतं भवति पृथक्तया न भाति। गंगात्व ग्रहणेन अतः गंगात्वावच्छिन्नं यद् गंगा तद्ग्रहणेनापि तादृशनालिकायाः जलस्यापि ग्रहणं गंगापदवाच्यत्वेन तज्जलं व्यवहारतां लभते
तथै इदानीम् अस्माकं प्रत्ययेन तिङा कृता तद्धितेन समासेन वा अभिधानं जातम् अभिहिते सति सः अंतर्भूतः प्रादिपदिकार्थे अंतर्गतः आगतः तस्य इदानीं प्रादिपदिकार्थत्वेन प्रतीति भवति। यथा गंगा मध्यपतितं जलं गंगा ग्रहणेनैव तस्य जलस्य ग्रहणं भवति तथैव इदानीम् अस्माकं प्रादिपदिकार्थान्तर्गतत्वेन तस्य सर्वस्यापि अर्थस्य प्रादिपदिकार्थत्वेनैव इदानीं खलु ग्रहणं भवति। तस्मात् प्रादिपदिकार्थे वर्तमानात् प्रादिपदिकात् अत्र अस्माकं प्रथमा भवति न अनेन वचनेन सह सूत्रकार वचनस्य विरोधः। यदि विरोधः स्यात् सूत्रकारः अन्यद् ब्रवीत कथयति एवञ्च वार्तिककारः अन्यद् गदति तदानीं यथोत्तरमुनीनां प्रामाण्यम् इति कृत्वा उत्तरस्मिन् मुनौ प्रामाण्यं स्यात् अपरस्मिन् तत्र किं स्यात् तस्य अपरस्य तस्मिन्नेव किं मतिः मतं नियोजनीयं भवेत्। अतः इदानीं नास्ति तत्र विरोधः। अतः उभयोः आचार्योः ऐकमत्यं वर्तते इति अस्माकम् एवं रीत्या विवरणेन आगतः पक्षः। अतः नास्ति कश्चन विरोधः तदेव कथयति। अत्र कारकशक्तिः इति पदम् उक्तं किञ्चिदहं प्रसङ्गात् अत्र ब्रवीमि। कारकविषये यथा आदौ मया उक्तः शक्तिः कारकं शक्तिमत्कारकम् इति द्वौ पक्षौ भवतः। अस्माकं सप्तमी पंचम्यौ कारकमध्ये इदम् एकं सूत्रं प्रतिपादयामास अस्माकम् आचार्यः भगवान् पाणिनिः लिलेख। तत्र भाष्यकारेण यः दृष्टान्तः उक्तः द्वयाद्वयन्ने वा भोक्तः अद्य भुक्त्वा। अत्र एका एव कर्ता वर्तते येन अद्य भोजनं कृतं दिनद्वयानन्तरमपि सः एव कर्ता भोजनं करिष्यति। तर्हि एका एव तत्र कर्ता वर्तते कारकं तत्र कर्तृद्वयं न वर्तते। तर्हि अद्य भुक्त्वा द्वैहाद् वा भुक्ता इत्यत्र या मध्ये काला वर्तते द्वैहाद्वह्ये इत्यत्र कथं पंचमी सप्तमी स्यात् तदानीम् उच्यते कारक पदम् अत्र शक्ति पदम्। अतएव आचार्येण अस्माकं श्रीमता भट्टोजी दीक्षितेन स्वकीये ग्रन्थे कौमुदी ग्रन्थे वृत्तौ लिखितं शक्तिद्वय मध्ये कारक मध्ये तस्य विवरणं तैः कृतं। शक्तिद्वय मध्ये अत्र एका कर्ता तस्मिन् कर्तरि नाना शक्तयः भवन्ति। नाना इति कृत्वा तत्र या अस्माकं भुजक्रियानिरूपित या कर्तृत्व शक्ति सा भिन्ना भिन्ना। अद्य कश्चन जनः चतस्रा रोटिकाः खादति दिनद्वयानन्तरं द्वे रोटिके खादति चेत् तर्हि किम् आगतम्? एकः एव। इदानीं तस्य सामर्थ्यं भिन्नं भिन्नं जातं। रोगादिनः प्रतिबन्धकादिनः बहुविधं प्रतिबन्धक कदाचित् बहु प्रसन्नता जायते तदा भोजनं न्यूनं भवति। कदाचित् बहु कष्टं जायते तदापि भोजनं न्यूनं भवति। एवमेवं किमपि प्रतिबन्धकवशात् किमपि कश्चन एतादृशः वर्तते कारणविशेषः तदानीं सा शक्ति भिन्ना वर्तते इति कृत्वा शक्तिद्वय मध्ये
अतः अत्र आचार्येण एवञ्च इदमेव सूत्रम् इदं विवरणम् अस्माकं शक्तिः कारकम् इत्यस्मिन् पक्षे वर्तते। मानं शक्तिमत् कारकम् इति तु प्रति सूत्रं वयं पश्यामः कर्मण द्वितीया। अत्र कः निर्देशः कृतः? कर्मण द्वितीयानां फलाश्रयः इति कर्म शब्दस्य फलाश्रयः तस्मिन् द्वितीया भवति। आश्रयः नाम धर्मी इति कृत्वा अनेन कर्मण द्वितीया अपादाने पंचमी इत्यादि साक्षात् यथा सुत सूत्रास करणावसरे अस्माकं शक्तिमत् कारकम् इति पक्षः समायाति। तस्मात् शक्तिः कारकं शक्तिमत् कारकं तत्र शक्तिः कारकम् इति पक्षम् अंगीकृत्य अयम् अर्थात् कृतः वर्तते। कारक शक्तौ कथितमस्ति। यदि अस्माकं शक्तिमत् अयं पक्षः स्यात् तर्हि कारके अन्येन अभिहिते स्वार्थे एवं विवरणं भविष्यति। तदानीं कारक शक्तौ विवरणं न, कारके अन्येन अभिहिते स्वार्थे एवं तत्र कल्पना करणीया वर्तते। अतः द्विधा अस्य शक्तिवत् पक्षे अस्य वार्तिक वचनस्य अर्थः भविष्यत् तत्तत् प्रातिपदिकार्थ इदानीं गत न वक्तव्यं भविष्यति। तत्तत् प्रातिपदिकार्थ कारक कारके अन्येन अभिहिते स्वार्थे प्रातिपदिकात् प्रथमा। यदा शक्तिः तदानीं गत अन्तः भवति धर्मः इति कृत्वा तत्तद् प्रातिपदिकार्थगत कारकशक्तौ अन्येन अभिहितायां स्वार्थे प्रातिपदिकात् प्रथमा इत्यर्थः। अतः न तद्विरोधः वार्तिकवचनस्य नास्ति विरोधः सूत्रवचनेन सह इति विरोधः अपगतः। तदेव एतेन ये एवं उद्भावयन्ति वार्तिककारस्य मते प्रत्यार्थत्वं नाम प्रथमार्थत्वं कारकस्य येन एवं उच्यते प्रातिपदिकार्थमात्रे वर्तमानात् प्रथमा तस्य मति कारकस्य प्रत्यार्थत्वं न यः वदति सः इदानीम् अस्माकम् अपास्तः वर्तते। तदेव कथयति एतेन उक्त व्याख्यानेन एतादृश वार्तिक अर्थकरणेन तन्नये वार्तिकनये कारकस्य प्रत्यार्थत्वं तव तु प्रातिपदिकार्थमात्रे प्रथमा इति या कथनवादी वर्तते तस्य मते तन्न इति यः विरोधः इति अपास्तम्। स विरोधः इदानीम् अपगतः। सः विरोधः नष्टः नास्ति इदानीं विरोधः इति अस्माकम् आचार्येण उभयोः वचनयोः ऐक्यवाक्यता उक्तः। यतो उभयस्मिन्नपि कल्पे स्वार्थे इति लिखति। प्रातिपदिकात् प्रथमः वार्तिककारमतेऽपि प्रातिपदिकार्थे प्रथमा एवञ्च सूत्रकारस्यापि मते स्वार्थेनां प्रातिपदिकार्थे प्रथमः इति कृत्वा नास्ति कश्चन विरोधः। इदानीं वार्तिकविरोधं निराकृत्य तदेव स्मारयति यद एतेषां मते किमस्ति अस्माकं प्रवृत्ति निमित्त तदाश्रयः इति प्रातिपदिकार्थः। तदानीं कृष्णः श्रीः ज्ञानं न अस्मिन् कल्पे प्रातिपदिकार्थस्य उदाहरणम्। कस्य लिंगाधिक्यस्य। इदानीं प्रातिपदिकार्थ विषयकं यद् विवरणं प्रवृत्ति निमित्त तदाश्रयः
तद्विवरणं संपन्नं तत्र केनचिद विरोधावद्भावितः वार्तकेन वार्तकेन सह तदानीं सः विरोधः अपि इदानीम् अपगतः। वार्तकेन सह आसीत्, सः विरोधोऽपि इदानीम् अपगतः। सम्प्रति प्रातिपदिकार्थ लिंग परिमाण वचन मात्रे प्रथमा इदानीं लिंगार्थं निरूपयति। तदेव इदानीं कथयति तटादि शब्दानामपि। इदानीम् अस्माकं तट शब्दः, कृष्ण शब्दः अन्यत् लिंगकाः वा तटादि शब्दानामपि लिंगं वाच्यमेव। यदा अस्माकं कस्यचित् एवं मनसि सन्देहः न स्यात्, यतो हि प्रवृत्तनिमित्तदाश्रयार्थः गृहीतः, सः तत्र प्रातिपदिकार्थान्तर्गतः वर्तते। तदव्यतिरिक्तः अर्थः लिंगादिरूपः अर्थः सः न तटादि शब्दस्य वाच्यः। तं भ्रमम् इदानीम् अपाकरोति। तटादि शब्दानामपि अस्माकम् अन्यतलिंगाः तटादि शब्दाः मपि लिंगं वाच्यम्, अर्थात् लिंगं वाच्यमेव। यथा तटतटत्वं तस्य वाच्यं तथैव तस्य पुंस्त्वं स्त्रीत्वं नपुंसकत्वं वाच्यमेव, न अवाच्यम्। अतः एव पदम् अत्र नियोजयति वाच्यमेव। अतः इदानीं लिंगग्रहणस्य सार्थक्याय आचार्य किं करोति? भूमिकाम् आरचयति। किमस्ति अस्माकं लिंगग्रहणं कथं सार्थकं भवेत्? तदानीं कथयति आचार्य तटादि शब्दानां लिंगं वाच्यं तच्च लिंगं प्रातिपदिकार्थापेक्षया प्रवृत्ति निमित्त तदाश्रयः तद अतिरिक्तं लिंगं वर्तते। अतः प्रातिपदिकार्थेन तत्र प्रथमा नायतमायाति। तत्र प्रथमाकरणाय कः कल्पनीयः? तत्र आचार्येण लिंगग्रहणस्य तत्र कल्पना कृता वर्तते। लिंगग्रहणद्वारा तत्र लिंगाधिक्ये प्रथमा भवति। तदेव तटादि शब्दानामपि यथा कृष्णादि शब्दानां लिंगवाच्यं भवतां मते नियतोपस्थितवादिनां मते, तथैव अन्यतोपस्थितिकानां तटादि शब्दानामपि लिंगं वाच्यमेव। अतः कथयति अपि शब्दस्य यदा नियतलिंगस्थले किं भवति? वाच्यत्वं तथैव अत्रापि वाच्यत्वं वर्तते। अर्थात् प्रातिपदिक वाच्यत्वनां प्रातिपदिकार्थानां प्रातिपदिकवाच्यः प्रातिपदिकजन्य बोधविषयीभूतः। प्रातिपदिकजन्य उपस्थिति विषयत्वेन यथा अस्माकं मते तटतटत्वस्य ग्रहणं भवति, तथैव तटादि यत् प्रातिपदिक संज्ञकं वर्तते तट तद्जन्यायः उपस्थिति तटतटत्वस्य तथैव लिंगस्यापि। एतावतः तट प्रातिपदिकजन्य उपस्थिति विषयीभूताः किं भवन्ति? अस्माकं एते सर्वेपि अर्था भवन्ति। प्रातिपदिकजन्य उपस्थिति विषयीभूता तटतटत्वं पुंसत्वादिकम् आगच्छति। पुनः लिंगग्रहणं व्यर्थं भवति। व्यर्थं सत् ज्ञापयति प्रवृत्ति निमित्त तदाश्रयः एवत्र प्रातिपदिकार्थपदेन अस्मिन् सूत्रे ग्रहणं। कदा वैयर्थापत्ति? यदा प्रातिपदिकार्थः वर्तते लिंग। यदि प्रातिपदिकार्थः लिंग नास्ति तदानीं कथं वैयर्थापत्ति? अतः वक्तव्यं भवति तटादि शब्दानामपि लिंगं वाच्यमेव। अतः लिखति लिंगं वाच्यमेव। तर्हि इदानीं तटपदेनैव तटतटत्वस्य बोधः, तथैव पुंस्त्वस्यापि बोधः, स्त्रीत्वस्यापि बोधः, नपुंसकत्वस्यादि बोधः। तर्हि प्रत्ययानां
किं प्रयोजनम् ये अस्माकं विसर्गादयः पुल्लिङ्गे भवन्ति घी प्रत्यय स्त्रीत्वे भवति द्वित्वे एवञ्च तत्र अमादेशः तत्र नपुंसकत्वे द्वित्वे भवति तदानीम् एतेषां का गतिः तदानीं वदति द्योतकास्तु विसर्गादयः द्योतकत्वं द्योतकाः द्योतकवाचकयोर्मध्ये अस्ति कश्चन भेदः यस्माकं द्योतकः यः द्योत्यो अर्थः भवति सा द्योत्यो अर्थः बाहुल्येन यदि बाधादिकं नास्ति असति बाधके द्योतक जा द्योत्यो अर्थः सः विशेषणतया भासते वाच्यो अर्थः विशेषणतया विभासते विशेषतया विभासते तत्रापि यदि वाच्यपदेन विशेष्यभूतार्थाग्राह्यः यथा अस्माकं मनोरमायां शब्दरतने पदार्था पदार्थेन अन्विति नद पदार्थैकदेशे निधि विवरण प्रसंगे पदजन्य प्रतीति विशेष्या पदार्थः तथै प्रातिपदिकार्थवाच्यत्वन्नां प्रातिपदिकार्थजन्य विशेष्य भूतायदार्थः तदानीं वाच्यत्वं विशेषतैव भासते इत्थमपि वक्तुं वयं शक्नुमः द्योतकास्तु असति बाधते सर्वत्रैव विशेषणतैव भासते अतः द्योतकास्तु विसर्गादयः इदानीम् अस्माकं विसर्गः किं करोति यदा विसर्गः समविव्यहारः भवति यदि द्योतकत्वन्नाम स्वसमविव्याहृत पदनिष्ठ शक्त्यभिव्यञ्जकत्वम् यथा अस्माकं तट ततः वर्तते सुप्रत्यय बुद्धौ पुंस्तत्वं निधाय कश्चन सुप्रत्ययम् आनयति तदानीं तत्र नपुंसकत्वम् आधाय नागतः इति कृत्वा विसर्गः आगच्छति विसर्गः भवति खर्वसानुवृत्ते एवञ्च लोपादि कृते खर्वसाजुन विसर्जित विसर्गे कृते तटः इति निष्पद्यते तदानीं तटः इत्यत्र तट इति प्रकृतिः सुस्थानिकः प्रत्ययः तदिस्तर्रु पुनः यः विसर्गः सस्माकं बिन्दुद्वयः वर्तते सः तटवृत्तिः पुंस्त्वं द्योतयति नपुंसकत्वं न द्योतयति स्त्रीत्वं न द्योतयति शक्ति स्वाभाव्यात् तस्य शक्ते स्वभावः वर्तते फलबल कल्प स्वभावमेव शरणमत्र यथा अयं जनः अनेकाः अनेन जनेन रोटिका खादिताः अत्र किं कारणम् अयं रोटिका द्वयेन खादनेन तावान् बलवान् वर्तते अयं बहुभिः रोटिकाभिः भूयते उदरे तथापि सः तावान् शक्तिमान् न भवति एवमपि लोके दृश्यते कश्चन जना बहु खादति शक्तिः तत्र न्यूना कश्चन न्यूनं खादति शक्ति महान् तत् शक्ति महती भवति एवं कृत्वा किं कल्पनीयं तदानीम् इदमेव उच्यते व्युत्पत्ति वैचित्रम् इदमेव उच्यते अस्माकं शक्ति स्वाभाव्या तस्य स्वभावः वर्तते वयं तत्र किं कुर्मः अयं छात्रः सम्यक् अवगच्छति अयं सम्यक् न अवगच्छति अत्र किं कारणं तस्य स्वभावमेव कारणं भाष्यकारः वदति अतः शक्ति स्वभावः वर्तते विसर्ग समव्यहारे इदानीं पुंस्त्वं भाति इति कृत्वा कथयति द्योतकाः विसर्गादयः एवञ्च अतः विसर्ग संहारे पुंस्त्वम् एवञ्च अमसमव्यहारे तत्र नपुंसकत्वम् एवञ्च घी प्रत्यय समव्यहारे अस्माकं स्त्रीत्वस्य भानं भवति इति कृत्वा इदं स्त्रीत्वम् इदमस्माकं पुंस्त्वम् इदं नपुंसकत्वं यद् वर्तते तच्च प्रवृत्तिनिमित्त तदाश्रयात् अतिरिक्तं वर्तते प्रवृत्तिनिमित्तमस्माकं तटत्वं तदाश्रयः वर्तते तट तदतिरिक्तं वर्तते स्त्रीत्वं पुंस्त्वं नपुंसकत्वं प्रातिपदिकार्थेन प्रथमान सिद्धा अतः सूत्रे लिङ्गग्रहणं सार्थकम् तटादिशब्दानामपि लिङ्गं वाच्यमेव द्योतकास्तु विसर्गादयः
आदिपदेन विसर्गः तदादिपदेन किं कार्थग्राह्यः अमादिकं ङीप पूर्वं तदानि कथं भो विसर्गः पश्चादागच्छति पूर्वं किं कृत्वा कथमेवं कल्पयति तदानीं पूर्वं तत्तल्लिङ्गं बुद्धस्थीकृत्य अर्थं बुद्ध्वा शब्दर्थः पूर्वमस्माकं भवननिर्माणाय मानचित्रं मस्तिष्के भवति कथं कथं भवनं करणीयं तदनन्तरं कश्चन भवनरचनायां प्रवृत्तो भवति मानचित्र इत्युच्यते तद्वत् अस्माकं मानचित्रवत् अस्माकं अन्तःकरणे किं तत्तद्लिङ्गं बुद्धस्थीकृत्य बुद्धिविषयीकृत्य बुद्धस्थीकृतनां बुद्धिविषयीकृत्य अतः इदानीं बुद्धस्थीकृत्य तस्य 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 नाम विसर्गस्य स्त्री प्रत्ययस्य एवं सुस्थाने अं प्रत्ययस्य साधुत्वान्वाख्यानं साधुत्वबोधनम् अन्वाख्यानं नाम साधुत्वकथनं तदेव कथयति पूर्वं विसर्गोत्पत्तेः प्राक् सुत्पत्तेः प्राक् तत्तद्लिङ्गं स्त्रीलिंगम यथा यथा यस्य यस्य लिंगस्य तदंताकरणे विवक्षा वर्तते तादृशलिंगं बुद्धस्थीकृत्य बुद्धिविषयीकृत्य तस्य तस्य प्रत्ययानां प्रत्यस्थानिक विसर्गादेः किं करोति साधुत्वान्माख्यानं प्रयोगकर्ता करोति किं करोति यः तटः इति प्रयोगं कर्तुं वाञ्छति तदानीं सः तटशब्द पुंस्त्वेन वक्तुं कामयमानः या वर्तते स किं करोति अस्माकं तदानीं सः पुंस्त्वं बुद्धि विषयीकृत्य तदानीं सुस्थाने रु एवं विसर्गादिकं क्रमेण करोति यदि कश्चन वर्तते अस्माकं वक्तुकाम नपुंसकत्वं तदानीं तत्र सुस्थाने अमादिकं करोति इति कृत्वा अतः पूर्वं तत्तद्लिङ्गं बुद्धस्थीकृत्यैव तस्य तस्य विसर्गादेः साधुत्वान्वाख्यानं भवति। इदानीम् अपरः वदति भो किं वर्तते इदानीं लिङ्गं न ततो नियतोपस्थितिकं यतो हि अस्माकं नियमः कल्पितः अस्माभिः नियतोपस्थितिकः प्रातिपदिकार्थः तं पक्षम् इदानीं शब्दतः आचार्य नागेशः निराकरोति कथयति नियमांश निवेशे तु न मानम् यः त्वया नियमः कृतः या व्याप्य व्यापक भावः कल्पितः यस्मिन् उच्चरते प्रातिपदिके यस्य अर्थस्य नियमेन भानं भवति सः सर्वोऽपि प्रातिपदिकार्थः उच्चरित प्रातिपदिकनिष्ठ व्याप्यतानुरूप व्यापकतावदुपदितै भूतोऽर्थः प्रातिपदिकार्थः यः अर्थः त्वया कल्पितः लिङ्गग्रहणद्वारा तकथ लिङ्गग्रहणं तस्मिन् न मानं वर्तते अपितु प्रवृत्ति निमित्त तदाश्रय एतादृश संकुचितः यः अर्थग्राह्यः तत्र मानम् अस्माकं लिङ्गग्रहणं न तु अस्माकं लिङ्गग्रहणं नियतोपस्थितक इत्यस्मिन् कल्पे मानं प्रमाणं वर्तते तदेव कथयति पूर्वं इदानीं नियमांश निवेशे तु न मानं यः नियमः कल्पितः तस्मिन् नियमांश निवेशे तु न मानम् तदेव इदानीं कथयति अर्थात् किं जातम् एतेषाम् आचार्याणां मते लिखति इदमेव अभिप्रेत्य अर्थात् इदानीं नियमांशे किमपि प्रमाणं नास्ति अतएव वृत्तिग्रन्थे वृत्तौनां वृत्तिग्रन्थे काशिकायां विवर्तते प्रक्रिया कौमुदी ग्रन्थे विवर्तते अतः वृत्तिपदेन वृत्तिग्रन्थाः ग्राह्याः अतः वृत्तौनां वृत्तिग्रन्थे इदमेव अभिप्रेत्य नियमांशे किमपि मानं नास्ति इदमेव अभिप्रेत्य अथवा प्रवृत्ति निमित्त तदाश्रय एव अर्थात्र ग्राह्यः
इदमेव अभिप्रेत्य वृत्तौ प्रातिपदिकार्था सत्ता इत्युक्तम् आचार्यैः। वृत्ति ग्रंथे काशिका वृत्तौ काशिका ग्रंथे प्रक्रियाकौमुदी ग्रंथे प्रातिपदिकार्थ पदेन कारकाग्राह्यः सः सत्ता इत्युक्तम् तदानीं कथयति इदमेव अभिप्रेत्य वृत्तौ नियमांशेमानं नास्ति अथवा इदमेव यद् मया पूर्वोक्तं तदेव अभिप्रेत्य वृत्तव्यं लिखितः अतः यद् उत्तरं विवरणं करोति तस्य फलितार्थं सत्ताया उपलक्षणं करोति तेन वयं चिन्तयामः इदमेव अभिप्रेत्य नियमांशे नास्तिमानम् अपि तु प्रवृत्ति निमित्त तदाश्रय अर्थग्राह्य लिङ्गग्रहणेन एतादृश मनसि अभिप्रेत्य अंगीकृत्य स्वीकृत्य वृत्तौ लिखितं प्रातिपदिकार्थः सत्ता इत्युक्तम्। अर्थात प्रातिपदिकार्थ लिंग परिमाण वचन मात्रे प्रथम इत्यस्मिन् सूत्रे प्रातिपदिकार्थ पदेन खलु सः अर्थग्राह्यः का अर्थः सत्ता अर्थग्राह्यः न तु तत्र अर्थः नियतोपसिद्ध का अर्थ न ग्राह्यः। तर्हि कथयति सत्तार्थ ग्रहणे सत्ता धर्मः धर्ममात्रस्य भानं लोके न भवति इति कृत्वा सत्ता तर्हि सत्तानां कस्यचित् मनसि एवं भ्रमः स्यात् सत्तानां जाति आद्यस्त्रयः सत्तावन्तस्त्रयस्तु आद्या उदाहरिता मुक्तावल्याम् आगच्छति। तर्हि सत्ता नैयायिकरीत्या द्रव्ये गुणे कर्मणि वर्तते तर्हि किं स्यात् इदानीम् अतिरिक्ते सत्तार्थः न गच्छेत अभावादौ तदानीं कथयति भ्रमः अपकरणीयः अत्र न तादृशः सत्ता पदार्थः सोऽपि अस्ति चिन्ता नास्ति ततोपि अतिरिक्तः अपि अर्थात् ग्राह्यः केवलं नैयायिकरीत्या सत्ता या वर्तते अस्माकं सः एव अर्थात्र ग्राह्य इति न सोऽपि अर्थः तदोऽपि अर्थः इति कृत्वा कथयति सत्तेति प्रवृत्ति निमित्तोपलक्षणं सत्तापदम् अत्र यथा अस्माकं द्रव्य गुण कर्मणां प्रवृत्ति निमित्तं सत्ता वर्तते तेषां नये तदवत प्रवृत्ति निमित्त मात्र से इदम् उपलक्षणं प्रवृत्तेः अर्थबोधन शक्तेः इदं निमित्तं वर्तते प्रवृत्तेः निमित्तं कारणम् इति कृत्वा शक्यतावच्छेदकं प्रवृत्ति बहु अस्माभिः प्रवृत्ति तदाश्रय एतत्र बहु निरूपितं वर्तते तथा एव भवद्भिः श्रोतव्यम्। अतः इदानीं कथयति प्रवृत्ति निमित्तम् उपलक्षणम् उपलक्षणं तद् भवति सबोधकत्वे सत्त्वेतरबोधकत्वम् अत्र उपलक्षणम् न विद्यमानत्वे एवं अत्र उपलक्षणं नास्ति। अत्र उपलक्षणस्य अर्थः स्वबोधकत्वे सति स्वेतरबोधकत्वम् उपलक्षणं सत्तः आत्मानं बोधयति आत्मातिरिक्तमपि अर्थं बोधयति घटत्वं पटत्वम् आकाशत्वादिकम् एतादृश अभावत्वादिकम् अतः प्रवृत्ति निमित्तोपलक्षणम्। आश्रयः कथं न उक्तः तर्हि तेन भवद्भिः विवरणं त्वया क्रियते भवद्भिः क्रियते विवरणं तर्हि सत्ता कस्य उपलक्षणं प्रवृत्ति निमित्तस्य तर्हि प्रवृत्ति निमित्त त्वया कः अर्थः गृहीतः प्रवृत्ति निमित्तदाश्रयार्थः गृहीतः तदा आचार्यः वदति प्रवृत्ति निमित्तं सत्तः या उपलक्षणं प्रवृत्ति निमित्तः निमित्तभूतः कश्चन धर्मः भवति इति कृत्वा किमागच्छति धर्मः आश्रयमन्तरः अनुपन्ना भवति अतः स्वाश्रयम् आक्षेपति इति कृत्वा सत्तयः कस्य आक्षेपः सत्ता आश्रयस्य आक्षेपः। यथा अस्माकम् आचार्याः मीमांसकाः वदन्ति खलु तत्र तिङर्था भावना भावनया कस्य आक्षेपः भावना आश्रयस्य आक्षेपः गोपदस्य गोत्वे शक्ति तदानीं कस्य आक्षेपः गोत्वाश्रयस्य आक्षेपः एवं तत्र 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 तेषु तेषु ग्रन्थेषु तेषु तेषु
आचार्य विशेषेषु एवं अस्माकं व्याख्यान उपलभ्यते। तथैव अत्रापि सत्ता अमूर्त पदार्थ तेन तदाश्रयस्य खलु आक्षेपः भवति। सत्येति तदेव कथयति सत्येति सत्येति एवं प्रवृत्ति निमित्तोपलक्षणम् आश्रयस्तु तदाक्षेप्तत्वात् न पृथक् उक्तः वृत्तौ। अत्र तु मया पृथक् उक्तः आचार्य नागेशः मया तु प्रवृत्ति निमित्त तदाश्रयश्च इति कृत्वा पृथक् उक्तः, तत्र पृथक् न उक्तः। कुतः न उक्तः? कस्य लाभः भवति? तदानीं कथयति आक्षेपेणैव। कस्य लाभः? आक्षेपेण अस्माकं प्रवृत्ति निमित्त आश्रयस्य लाभः भवति। तदेव कथयति इदानीं सत्येति प्रवृत्ति निमित्तोपलक्षणम् आश्रयस्तु तदाक्षिप्तत्वात् न पृथक् उक्तः। एवञ्च इदानीं किमागतं, किं फलितार्थं सम्पन्नं? तदानीम् अस्माकम् आचार्यः वदति भट्टोजीदीक्षितेन ये पक्षाः उक्ताः प्रातिपदिकार्थस्य उदाहरणरूपेण ये दृष्टान्ताः उदाहरिताः कृष्णः श्रीः ज्ञानम् इदानीम् एतस्य मते न प्रातिपदिकार्थस्य इमानि उदाहरणानि अपितु एतानि उदाहरणान्यपि लिंगाधिक्यस्य यथा अस्माकं तटादिकं तदेव इदानीं लिखति। एवञ्च प्रातिपदिकार्थ इत्यस्य अलिङ्गाः इत्यस्य तात्पर्यम् अव्ययानि। एवञ्च अलिङ्गः एवञ्च किं लिखति? प्राग् इत्यस्य अलिङ्ग एकं प्रवृत्ति निमित्तकाश्च अव्ययपुमादयः उदाहरणम्। अव्ययपुमादयः इति बहुवचनान्तम्, उदाहरणम् एकवचनान्तम्, वेदाः प्रमाणम् इति वदति। इदानीं प्रातिपदिकार्थस्य अलिङ्ग प्रवृत्ति निमित्तक येषां लिंग प्रवृत्ति निमित्तकं नास्ति अव्ययानि। एवञ्च लिंग प्रवृत्ति निमित्तकाः येषां केवलं लिंग प्रवृत्ति निमित्तक अत्र इत्यस्य लिंग प्रवृत्ति निमित्तकाश्च अव्ययाद पाठस्य अलिंग लिखितमस्ति। अलिंग इति अस्मिन् ग्रन्थे असाधु पाठः। प्रातिपदिकार इत्यस्य उभयमस्ति। प्रातिपदिकस्य अलिङ्गाः तर्हि पृथक् करणीयम्। अलिङ्गाः इति पृथक् करणीयम्। अत्र एकः पाठः तक्तः वर्तते। प्रातिपदिकार्थ इत्यस्य अलिङ्गाः इत्यन्वयः एवञ्च लिङ्गप्रवृत्तिनिमित्तकाः। अत्र एकः अस्माकं ग्रन्थे तक्तः वर्तते शब्दः। अलिङ्गः तु वर्तते, लिङ्गः परित्यक्तः वर्तते इति कृत्वा अलिङ्गाः लिङ्गप्रवृत्तिनिमित्तकाश्च अव्ययपुमादयः उदाहरणम्। किं भवति अस्माकम्? अव्ययपुमादयः उदाहरणम् इति वदन्ति। अर्थात् अव्ययपदवाच्याः तु सर्वे, परन्तु लिंग प्रवृत्ति निमित्तक शब्दः यथा नपुंसक शब्दः, लिंग प्रवृत्ति निमित्तक शब्दः स्त्री शब्दः, लिंग प्रवृत्ति निमित्तक शब्दः पुं शब्दः इति कृत्वा लिंग प्रवृत्ति निमित्तक इति शब्दाः अर्थात् स्त्री पुं नपुंसक अव्ययानि इदानीम् अस्माकं प्रातिपदिकार्थस्य उदाहरणम् अतिरिक्तं सर्वं कृष्णाश्री ज्ञानं। कस्य उदाहरणं? लिंगाधिक्यस्य। इदानीम् तदेव कथयति। अपरञ्च कथयति, स्त्री तदेव कथयति,
स्त्री स्त्रायेति सुप्रशोणिति यस्यां सा स्त्री इति स्त्री शब्दस्य व्युत्पत्ति अत्र प्रत्ययो भवति स्त्र तदनन्तरं गीपादि प्रत्यय कृते स्त्री भवति तर्हि स्त्री प्रातिपदिकं स्त्री पश्चात् अतः कथयति प्रातिपदिकग्रहणे लिंग विशिष्टस्यापि ग्रहणम् इति अस्माकम् आगच्छति इति परिभाषया तदेव लिंग विशिष्ट परिभाषया स्त्री शब्दस्य स्त्री शब्दोऽपि अस्यैव उदाहरणम् अस्य नाम प्रातिपदिकार्थस्यैव उदाहरणम् अस्माकं प्रातिपदिकार्थस्यैव उदाहरणं स्त्री शब्दापि वर्तते तस्मात् अन्ये सर्वे कृष्णादया तत्र लिंग प्रतीतेः आधिक्यात् तस्य लिंगाधिक्ये इत्यस्य उदाहरणम् कुतः उदाहरणं यतो हि तत्र कृष्ण कृष्णत्व इति कृष्ण शब्दस्य प्रवृत्ति निमित्त तदाश्रयः तदतिरिक्तं पुंस्त्वादिकं तथैव अस्माकं ज्ञान ज्ञानत्वं प्रवृत्ति निमित्ताश्रयः तदतिरिक्तं नपुंसकत्वं स्त्री शब्दस्य स्त्री तत्र अस्माकं स्त्री शब्द स्त्री स्त्रीत्व इति प्रवृत्ति निमित्तं तदतिरिक्तम् अस्माकं स्त्रीत्वं एतावता प्रवृत्ति निमित्त तदाश्रय अतिरिक्तम् अत्र लिंगम अधिकं भासते प्रातिपदिकार्थेन तत्र प्रथमा न समायाति तत्र प्रथमा संपादनाय लिंगग्रहणं सार्थकं भवति अतएव कथयति अन्ये सर्वे लिंगाधिक्यस्य इत्यस्य उदाहरणम् अतः खट्वादि शब्दानापि तत्र प्रवृत्ति निमित्त लिंग प्रवृत्ति निमित्तकत्वा भावेनापि लिंगाधिक्ये तदेव लिंग प्रवृत्ति खट्वः किं खट्व स्त्रीत्वमस्ति तस्ते स्त्रीत्वं प्रवृत्ति खट्वात्व खट्वा इति तस्य प्रवृत्ति निमित्तदाश्रयः तदाधिक्यं किं वर्तते स्त्रीत्वम् इदमपि कस्य उदाहरणं लिंगाधिक्यस्यैव उदाहरणम् इदानीम् एकः परिकल्पना हिमानी वर्तते यथा मृडानी वर्तते अत्र पुंयोगादिकं महत्त्वम् अधिकं भासते तर्हि कथम् तदानीं किं स्यात् तदानीं कथयति अत्रापि प्रवृत्ति निमित्तस्य आरोपः करणीयः किं करणीयः अतः इदानीं यदा पूर्वम् उक्तमासीत् यथा मुख्ये तथैव आरोपितेऽपि प्रवृत्ति निमित्ते इदं सूत्रं प्रवर्तते सा मुख्यैव आरोपित तदाश्रयेऽपि अतएव गोपी इत्यादौ स्वार्थ प्रकृतेः लाक्षणिकत्वेऽपि न दोषः इति प्रवृत्ति निमित्तदाश्रय इति निरूपण प्रसंगे अयं खलु ग्रन्थः निरूपितः एतावता अस्माकं मृडत्व एकः अर्थः अपरः मया अर्थः कृतः आसीत् लिंग प्रत्यय समविहारे यो यो अर्थः भाति तत्सर्वोऽपि लिंगपद द्योत्यः वर्तते इति कृत्वा लिंग अर्थेन ग्रहणं भवति लिंगाधिक्येन मृडानि हिमानि इत्यादौ अपि तत्र भवति तथा च तत्र आरोपित मृडरूप प्रवृत्ति निमित्तम् आश्रय नास्ति कश्चन दोषः हिमानि इत्यत्रापि महत्व विशिष्ट हिमत्वं प्रवृत्ति निमित्तं स्वीकरणीयम् तदानीं तदाश्रयस्य हिमानि तत्र वर्तते तदतिरिक्तं स्त्रीत्वं वर्तते इदमपि लिंगाधिक्यस्य उदाहरणं वर्तते तस्मात् आचार्य नागेशस्य मते अस्माकं प्रातिपदिकार्थस्य उदाहरणं कश्चन पश्यति चेत् तर्हि वक्तव्यं स्त्रीः पुं नपुंसक शब्दः एवञ्च अस्माकम् अव्ययानि भवन्ति कृष्णः श्रीज्ञानम् इति नागेशस्य मते प्रातिपदिकार्थस्य न उदाहरणम् अपितु कस्य एतद् उदाहरणं भविष्यति तदानीं तत्र कल्पनीयं भवति अस्माकं लिंगाधिक्यस्य इति आचार्येण विस्तरेण लिंगाधिक्यस्य किं किम् उदाहरणं प्रातिपदिकार्थपदेन कोऽर्थग्राह्यः वार्तिकवचनस्य विरोधोऽपि अपगतः इदानीं प्रातिपदिकार्थ लिंग परिमाणवचनमात्रे प्रथमा इत्यस्मिन् सूत्रे यत् परिमाणग्रहणं वर्तते तस्य परिमाणग्रहणस्य अस्माकं चर्चा अग्रे भविष्यति एतावता इदानीम् अस्माकं लिंगग्रहणस्य
सार्थक्यम आचार्य नागेशेन प्रतिपादितम तच्च लिंगम लीनम अर्थम गम्यति वा लिंगम अर्थ सामर्थ्यम लिंगम इति तत्र मीमांसकैः ज्ञापकम लिंगम इति हेतु लिंगम इत्यादि रूपेण तत्र तत्र तैः तैः अर्थः कृतः वर्तते। परन्तु अस्मिन् प्रातिपदिकात् लिंग परिमाण वचन मात्रे प्रथमा इत्यत्र लिंगपदेन कः अर्थः ग्राह्यः तर्हि अत्र महाभाष्यकारेण यथा श्रियां सूत्रे तत्र स्त्रीत्वं पुंस्त्वं नपुंसकत्वमेवत्र लिंगपदेन ग्रहणं भवति न लिंगपदेन तादृश पारिभाषिकः यार्थः मीमांसायां वर्तते। ज्ञापकं वा लिंगं तादृश अर्थः वा यद्यपि तेषामपि कथञ्चित् संगति अस्माभिः कर्तुं शक्यते तथापि अत्र इदानीं लिंगपदेन तत्र स्त्रीत्वं पुंस्त्वं नपुंसकत्वं ग्राह्यं तत्रापि सत्त्वगुणाधिक्ये पुंस्त्वं भवति व्यवहारः रजोगुण आधिक्ये अस्माकं स्त्रीत्वस्य तेषां त्रयाणां गुणानां समानदशायां पुंस्त्वं तत्र भवति नपुंसकत्वं व्यवहारो भवति इति तत्र तत्र आचार्यैः तत्र तत्र वक्तव्यम्। एतच्च अस्माकं त्रिगुणात्मकोऽयं प्रपञ्चः अस्य प्रपञ्चस्य मूलभूता या प्रकृतिः त्रिगुणात्मिका सा त्रिगुणात्मिका प्रकृतिः सर्वत्र स्वकार्ये व्याप्ता वर्तते इति कृत्वा एकस्मिन्नपि शब्दे यथा एकः अर्थः वर्तते अयम् वर्तते अस्माकं ग्रन्थः अयं ग्रन्थः पुल्लिङ्गः इदं पुस्तकम् इति नपुंसकलिङ्गत्वेनपि एतस्य व्यवहारो भवति। अस्मिन्नेव अस्माकं कस्य व्यवहारः अयं ग्रन्थः पुंस्त्वव्यवहारः इदं पुस्तकं नपुंसकत्वव्यवहारः इयं पुस्तकव्यक्तिः इति उच्यमाने स्त्रीत्वस्य व्यवहारः। अतः अस्मिन् पदार्थे पुस्तके त्रयाणां लिङ्गानां तत्र व्यवहारः भवति। तदानीं त्रिगुणात्मिका प्रकृतिद्वारा एतेषां गुणानां व्यवहारकाले अस्माकं न्यूनाधिक्यभावः वर्तते अदृष्टवशात् तदानीं तादृशस्य शब्दस्य तत्र प्रयोगः भवति अदृष्टेव कल्पना तत्र करणीया इति कृत्वा इदञ्च लिङ्गम् अस्माकं वर्तते एव। अतः तादृशलिङ्गस्य ग्रहणं भगवता पाणिनिना स्वकीये सूत्रे कृतं। तेन लिङ्गग्रहणेन अस्माभिः आचार्यैः नागेश प्रभृतिभिः तैः आचार्यैः यथामति यथाशास्त्रं कल्पना कृता वर्तते। अतः प्रवृत्तिनिमित्तदाश्रयः लिङ्गग्रहणद्वारा कस्यचित् मते नियतोपस्थितिकः लिङ्गग्रहण बोधनं वर्तते भवेन्नाम परन्तु इदानीम् आचार्यनागेशस्य मते तत्र लिङ्गग्रहणसामर्थ्यात् प्रातिपदिकार्थपदेन प्रवृत्तिनिमित्तदाश्रयः लिङ्गग्रहणम् अत्र इदानीं सार्थकं तस्य उदाहरणानि कृष्णाश्रीज्ञानम् इत्यादिकं कल्पनीयम् इति शम।